शिवपुराणम् उमासंहिता। सत्यामेव परं ब्रह्म सत्यमेव परं तप सत्यामेव परो यज्ञः सत्यामेव परं श्रुतं सत्यं सुप्तेषु यज्ञर्ति सत्यं च परमं पदं सत्यानैव धृता पृथ्वी सत्ये सर्वं प्रतिष्ठितं तपो यज्ञस्य पुण्यं च देवर्षि प्रीतिपूजने अपो विद्या च ते सर्वे सर्वं सत्ये प्रतिष्ठितं सत्यं यज्ञा तपोयानं मन्त्रादेवी सरस्वती ब्रह्मचर्यं तथा सत्या मुकारा सत्यमेव च सत्येन वायुरभ्याति सत्येन तपते रविः सत्येनार्दिः दहति सर्ग्या सत्येन तिष्ठति पालनं सर्ववेदानं सर्वतीर्थावगाहनं सत्येन वहते लोके सर्वमात्म्योत्त संशयम् अश्वमेधा सहस्रं च सत्यं च तुलया धृतं लक्ष्माणि कृतावश्वैव सत्यमेवाविशेषते सत्येन देवा पितरो मानवोरगराक्षसा प्रियन्ते सत्यता सर्वे लोकाश्च सचराचरः सत्यमाहुः परं धर्मं सत्यमाहुः परं पदं सत्यमाहुः परं ब्रह्म तस्मात् सत्यं सदा वदेतः।